हिरण्यवर्णां मरणें सुवर्णस्रजां चन्द्रामहिन्मयीं लक्ष्मी जातवेदा ममावह तां ममावह जातवेदो लक्ष्मीमेवगामिनीं यस्यां हिरण्यं विन्द्यं मुन्दर कोम्मल मध्यल आ मुंदु कूडा पोंడి गवामंगेषु तिष्ठन्ति भुवनानि चतुर्दश तस्मात् तस्माच्च मम्मे स्यात् शान्तिं प्रयच्छमे गोमात्रे नमः अदे कूडा చేయాలి लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरंगधामेश्वरीं दासीभूत समस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाक्षलब्धविभव ब्रह्मेन्द्र गंगाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्गशोभाजमभेदमुद्राङ्गनैर्वहन्तीं कमलासनस्थां बालार्कगोडपुरदण्डे बालार्कगोडप्रतिभान्वयत्रां भजेऽहमम्बाङ्गीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते व्यासा पद्मासनस्था विमलगजतटे पद्मपत्रायताक्षी गंभीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरेया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिघनगजैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता అందరూ కూడా చెప్పండి గవాం అంగేషు తిష్టంతి భువనాని చతుర్దశ తస్మాద్ శివం ఏస్యాద్ అతః శాంతిం ప్రయచ్చమే గోమాత్రే నమః నమస్కారాన్ సమర్పయామి సకలోపచార పూజార్థే అక్షతాన్ సమర్పయామి అక్షం తినేసి దండం పెట్టండి మెల్లగా ప్రదక్షిణ చేయండి కొంచెం పక్కన ప్రదక్షిణ చేయండి नमस्तस्यै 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 नमो नमः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला अयोस्मिन् स्मरणार्थं सां समतो जयमङ्गलं मदेवाक्तं सुजनं मदेव नारावरं चन्द्रबलं मदेव विद्याबलं दैवबलं मदेव लक्ष्मीमते देवीं स्मरामि यत्र योगेश्च कृष्णो यत्र पार्थो धनधरः तत्र श्रीरुजयोभोजर्भवाने धर्मधर्मः कल्याण भागनं मध्यलायने पुरुषस्तमजन्मस्यं मृदामि शरणं भरं सर्वदा सर्वकार्येषु नास्ति देशाममङ्गलं येषां भविष्ठो भगवान् शिवाय शरणं हरिः लाभस्तेषां जयस्तेषां गजस्तेषां पराभवः येषामिन्द्रिय नश्यामो भवेस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः सम्बोधरश्च विकटो विघ्नराजो गणाधिपः देवकेतुर्जनार्थक्षः बालचन्द्रो गजाननः वक्रदण्डश्वकर्णो हिरण्यस्तम्भमूलः षोडशैतानि लक्ष्मणे छर्यानते विद्यारम्भे वाहे च प्रवेशे निर्गमे तथा
मे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टार्थसिद्ध्यर्थं मोदितो यस्तुनाथुमैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्व अंदर చెప్పండి సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే सर्वभूतेषु मातृरूपेण मनस्तुतां नमस्तस्यै नमो नमः गोमात्रे नमः नमस्कारान् समर्पयामि गोमात्रे जय जगदम्ब विश्वपालिनी माता की जय Kalau pun